अथ बिल्वाष्टकं प्रस्तूयते। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। त्रिशाखैः बिल्वपत्रैश्च ये छिद्रैः कमले शुभे शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। शालिग्रामशिलामेकां विप्राणां जातु चार्पये सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। लक्ष्म्यास्तन्नुत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम्। एकबिल्वं शिवार्पणम्। बिल्वाष्टकविदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। इति श्रीबिल्वाष्टकं सम्पूर्णम्।